உபாஸ்மே ஸ்ரீமஹபுரவே சர்வோக்கம் விஷஜே பவரோவிமூர்த்த அஸ்மருச்சரார விதாப்ப पीताम्बरं करविराजितसङ्खचक्रं कौमोदकी सरजिषं करुणासमुत्रं रादासगायमधिसुन्दरमन्तहासं वातालये शमणिशं कृति भावयामि नारायण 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 गुरुवायुरब्ध दशकं तोण ध्यानयोगः आदौ हैरण्यगर्भी तनुमविकलजीवात्मिकामास्ति तत्त्वम् जीवत्वम् प्राप्य माया गुणगणकचितो वर्तसे विश्वयोनि तत्रोद्वृद्धेन सत्वेन दुकुणयुकलम् भक्तिभावम् कतेन चित्वा सत्त्वं च हित्वा पुनरनुबहितो बद्धिता हे व सत्न्मा कदाचि खलु विजय रे दोशपोते प्रवृत्ते भूय्यषु प्रवृत्ति सतमसी दुर्निवारा चित्तं तावत् चितुनश

पृष्ठदेप्यो भवेयुः त्वञ्चासख्यातसख्ये ननु महिततमां श्रेयसां भक्तिमेकाम् त्वद्भक्त्यानन्दतुल्य कलु विषयजुषां सम्मतक्येण वा स्यात् त्वद्भक्त्या तुष्टबुद्धे सुखमिकचरतो विच्युता शासाः सर्वा स्युः सौख्यमयः सलिलगुहरगस्येवतो यैकमय्यः सोऽयं कल्विन्द्रलोकं कमलजभवनं योगसिद्धिश्च हृद्याः नाकाङ्क्षुत्येततास्तां स्वयमनुपतिते भात्यमानो मोक्षसौख्येप्यविघक्त बाध्यम चीज रसेन्द्र शांति हेतु तो भक्तवाक्रम्यमर कलु ते दुर्बल नीजय्यक सप्ता चे दीपिता चेदति किलता पूरीतापंचमे तथा प्रगति

संविचिन्त्योपरिष्ठा तत्रस्तं भावये त्वां सजलजलतरश्यामलम् कोमलाङ्गम् आनीलश्लक्ष्मकेशम् ज्व ज्वलितमगरसत्कुण्डलं मन्दहासः यन्तार्त्रं कौस्तुभश्रीपरिकतवनम् आलोरुहाराभिरामम् श्रीवत्साङ्घं सुभागुं मृतुलसतुतरं काञ्चनच्चायचेलं चारुष्णिधोरुमं धोरुमम्बोरुग ललितपतं पावयेकं भवन्तम् सर्वाङ्गेष्वङ्गरङ्गति मुकुर्तारयन्नीशचित्तम् तत्राप्येकत्र युज्ये वदनसर्जिसे सुन्दरे मन्दहासे तत्रा लीनन्तु चेत् परमसुखचित् अद्वैतरूपे विधन्वन् अन्यन्नो चिन्तयेयम् मुहुरिति समुपारुढयो भवेयम् ध्यान योगे सति पुनरिमात संसिद्धयस्ता दूर श्रुत कहमकमिकया खाम संपते मुरारे संप्राप्त विलभ विलंबावकम अखिलमिदनात्रिये कामयेगम నంత పూర్ణం భవనపురపతి బాహిమాం సర్వత గోవింద నామ సంకీర్తనం గోవిందగోవిందరే నమ పంచే ధ్యానయోగ आदौ हरण्यगर्पि धनुमभिगलजीवात्मिहामास्तिदस्त्वं जीवत्वं प्राप्य माया गुणगणकशिदो वर्धसे विश्वयोने ने तत्रोद्वृद्धे न सत्वे नद्गुणयुगलं भक्तिभावं कथेन स्थित्वा षत्वं सहित्वा पुनरनुबितो वर्तिदाहे त्वमेव सत्ोन्मेषा कदाचि खलु विषय रे दोशभ विभुमन भूये दो प्योशु ब्रवृत्ति सदमसी ब्रोत दुर्निवारा ब्रोतते दुर्वा कृदिनमिकमिद स्थानि सर्वाणि रोतुं दुर्ये द्वै कबभक्तिशरणमिति भवान् संसरूपिण्याकादि सन्ति श्रेयां शिभूयां शयमभि ऋषिविधया कर्मिणां निर्मितानि शूद्रानन्दाश्च सान्तः बहुविध कृष्णदेव्यो भवेयुः

द्वद्भक्तो बाध्यमाणो विच विषयरक्षैत्रिया शान्तिहेतोः भक्त्यैवाक्रम्यमाणैः पुनरमि खलु दै दुर्बलै राभियः सप्ता चित्ति पिधा चित्तहति किल यदा भूरि दारु प्रपञ्चं द्वद्भक्त्योके दयैव प्रदहति दुरिदं तुर्मदकवेन्द्रियाणाम्

संविसिन्त्यो वरिष्ठा तत्र स्तौ भावे त्वां स जल जलधर श्यामलं कोमलाकौ अवनीलश्लक्षणकेशं ज्वलिदमकर सत्कुण्डलमन्तकाशक यद्दात्रं कौस्तुभ श्रीपरिगद ீவத்ங்க முப்பேகத்த யுங்கே மதனே சுந்தரே மந்தே तत्राली नंदु सेदक वैतरूपे विदत्वन अल्यन्दो सिंतययं मुहुरुदी समुपारूणयो कोपवेयं। इत्तम् द्वत्या ध्यानयो केषदी पुनरणी मात्यस्टसम्षित्यस्तागा ஹயேயுர்முராரே ஃபிராப் விளம்பாமித்மே ட்ராவான பூர்ணம் பண்ண புரப்பாஹி மாம் சர்வா நமவிந்தீவனஸ்மரணம்